रामनामवनारिणे रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः। आञ्जनेयम् महावीरम् ब्रह्मविष्णु शिवात्मकम् करुणाकरपोषात्मम् रामदूतम् नमाम्यहम्। ॐ तत्संयोरावृणीमये गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्वरः स्वस्तिर्वाणशील्यः ऊर्ध्वम् जगातु वेषजम् शं नो अस्मधिपदे शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। ॐ सहस्रशीर्षः पुरुषः सहस्राक्ष सहस्रपादो समूमिम् विश्वतो वृत्ता अत्यद्दशाङ्गुलम् पुरुष एवेकम् सर्वम् यद्भूतम् यच्च मध्यम् उदामृतत्वस्येषानः यदन्नेनातिरोहते एतावानस्य महिमा अतोऽध्याया विश्वपूरुषाः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवे त्रिपादोऽर्थबुधैः पादोऽस्येह भवात्मनः ततो विश्वचक्रावतो शासनानशने अभि तस्माद्भिराडधायताम् विराजो अधिपूरुषः तथातो अत्यरिच्यवस्थाद्भूमिमतो वराः तत्पुरुषेण अविशाः देवायज्ञमतन्वता वसन्तोऽस्याशिराज्यम् ग्रीष्मेभ्यः शरद्दवेः सप्तास्यासम् परदयाः त्रिसप्तः समिता कृताः देवायज्ञम् तन्वाराः अवधृणपुरुषम् वशम् तम् यज्ञम् परीक्ष प्रोक्षम् न पुरुषम् जातमग्रतः तेन देवायज्ञम् ता साध्यावशेषे तस्मात्